अथर्वेदे चतुर्थाष्टके प्रथमोऽध्यायः। ॐ त्वामग्ने हविष्मन्तो देवं मर्तास ईळते मन्ये त्वा जातवेदसंसहव्या वक्ष्यानुषक् अग्निर्होतादास्वतः क्षयस्य वृत्तवर्षः संयज्ञासश्चरन्ति यं संवाजासश्रवस्य वाह उत स्मयम् शिशिं यथा न वञ्जनिष्टारणी धर्तारम् मानुषीणाम् विशामग्निम् स्वद्धरम् उत स्म दुर्गृभीयसे पुत्रो नः क्वार्याणाम् पुरोयो दग्धासि वनाग्ने पशुर्नयवसे अधस्मयस्यार्चयः सम्यक् संयन्ति धूमिनाः यदि महत्त्रितो दिव्युपध्माते पथमति शिशीते ध्मातरी यथा तवाहमग्न ऊतिभिर्मित्रस्य च प्रशस्तिभिः देशो युतो न दुरिता दुर्याममर्त्यानाम् तन्नो अग्ने अभीनरो रजिम् सहस्व आभर सक्षेपयत्सपोषयद्भुवद्वाजस्य सातय उतैधि पृत्सुनो वृधे अग्न ओजिष्ठमाभरद्युम्नमस्मभ्यमध्रिगो प्रणो रायापरेण सारत्सिवाजाय पन्थाम् त्वन्नो अग्ने अद्भुतक्रत्वा दक्षस्य मंहना त्वे असुर्या अमारुहत्क्राणामित्रो न यज्ञियाः त्वन्नो अग्न एषाङ्गयम् पुष्टिम् च वर्धय ये स्तोमेभिः प्रसूरयो नरो मघान्यानशुः ये अग्ने चन्द्रते गिरः शुम्भन्त्यश्वराधसः शुष्मेभिः शुष्मिनो नरो दिवश्चिद्येषाम् बृहत्सु कीर्तिर्बोधति त्मना तवत्ये अग्ने अर्चयो मह्यानन्दोयन्ति धृष्णुया परिज्मानो न विद्युतस्वानो रथो न वा आजयुः नूनो अग्न ऊतये सपाधसश्च रातये अस्माकासश्च सूरयो विश्वा आशास्तरीषणि त्वन्नो अग्ने अङ्गिरस्तुतस्तवा न आभर होतर्विभ्वासहम् रयिम् स्तोत्रभ्यस्तवसे च न उतैधि पृत्सुनो वृधे जनस्य गोपा अजनिष्टजागृविरग्निः सुदक्षः सुभिता जनम्यसे घृतप्रतीको बृहतादिविस्पृशाद्युमद्विभाति भरतेभ्यः शुचिः यज्ञस्य केतुम् प्रथमम् पुरोहितमग्निन्नरस्त्रिशतस्ते समीधिरे इन्द्रेण देवैः सरथम् सपर्हिषीदन्निहोताय यथाय सुक्रतुः असंवृष्टो जायसे मात्रो श्रुतिर्मन्द्रः कविरुदतिष्ठो विवस्वतः घृतेन त्वा वर्धयन्नग्न आहूतधूमस्ते केतुरभवद्दिविश्रितः अग्निर्नो यज्ञमुपवेतु साधुयाग्निन्नरो बिभरन्ते गृहे गृहे अग्निर्दूतो अभवद्धव्यवाहनोऽग्निम् वृणानावृणते कविक्रतुम् तुभ्येदमग्ने मधुमत्तमम् वचस्तुभ्यम् मनीषा इयमस्तु संहृदे त्वाङ्गिरः सिन्धुमिपावनेर्महीरापृणन्ति शवसा वर्धयन्ति च त्वामग्ने अङ्गिरसो गुहाहितमन्नविन्दञ्छिश्रियाणम् वने वने स जायसे मध्यमानः सहो महत्त्वामाहुः सहसस्पुत्रमङ्गिरः प्राग्नये बृहते यज्ञियाय ऋतस्य वृष्णे असुराय मन्म घृतन्न यज्ञ आस्ये सुपूतङ्गिरम् भरे वृषभाय प्रतीची ऋतम् चिकित्वा ऋतमिच्चिकिध्युतस्य धारा अनुतृन्धि पूर्वीः नाहञ्यातुम् सहसा न द्वयेन ऋतम् सपाम्यरुषस्य वृष्णाः कया नो अग्नऋतयन् ऋतेन भुवो न वेदा उचथस्य रम्याः वेदा मे देव ऋतुपाऋतूनान्नाहम् पतिम् सनितुरस्य राजः केते अग्नेरिपवे बन्धनासः के पायमः सनिषन्तद्युमन्ताः के धासिमग्ने अनृतस्य पान्तिक आसतो वचसः सन्ति गोपाः सखायस्ते विषुणा अग्न एते शिवासः सन्तो अशिवा अभूवन्
अथोर्षतस्वयमेते वचोभिररजूयते वृजिनानि ब्रुवन्ताः कस्ते अग्ने नमसा यज्ञमीट्टरतम् सपात्यरुषस्य वृष्णाः तस्य क्षयः पृथुरा साधुरेतु प्रसरस्राणस्य नहुषस्य शेषाः अर्चन्तः स्वाहवामहेऽर्चन्तः समिधीमहि अग्ने अर्चन्त ऊतये अग्ने स्तोमम् मनामहे सिद्धमद्यति विस्पृशाः देवस्य द्रविणस्य वाह अग्निर्जुषतनो गिरो होतायो मानुषेष्वा स यक्षद्दैव्यञ्जनम् त्वमग्ने सप्रथा असि जुष्टो होतावरेण्यः त्वया यज्ञम् वितन्वते तामग्ने वाजसातमम् विप्रावर्धन्ति सुष्टुतम् स नो रास्वसुवीर्यम् अग्ने नेमिरराम् इव देवांस्त्वम् परिभूरसि आराधश्चित्रमृञ्जसे अग्निम् स्तोमेन बोधय समिधानो अमर्त्यम् हव्या देवेषु नो दधत् तमध्वरेष्वीळते देवम् मर्ता अमर्त्यम् यजिष्ठम् मानुषे जने तम् हि शश्वन्त ईळते सृजा देवम् हृतश्च्युता अग्निम् हव्याय वोळ्हवे अग्निर्जातो अरोचदघ्नन्दस्योञ्ज्योतिषातमाः अविन्दद्गा अपस्वाः अग्निमीळेऽन्यम् कविम् घृतपृष्ठम् सपर्यत वेतु मे शृणवद्धवम् अग्निम् घृतेन वा पृथुस्तोमेभिर्विश्वचर्षणिम् स्वाधेभिर्वचस्युभिः प्रवेधसे कवये वेद्याय गिरम्भरे यशसे पूर्व्याय घृतप्रसत्तो असुरः सुषेवो राजो धर्ता धरुणो वस्वो अग्निः ऋतेन ऋतम् धरुणम् धारयन्त यज्ञस्य शाके परमे व्योमन् दिवो धर्मम् धरुणे सेदुषो नृञ्जातैरजाताम् अभियेन नक्षुः अम्भोजुवस्तन्वस्तन्वते पिबयो महद्दुष्टरम् पूर्व्याय स संवतो नवजातस्तु तुर्यात् सिंहन्न क्रुद्धमभितः परिष्ठुः माते वयद्भरसे पप्रधानो जनम् जनन्धायसे चक्षसे च वयो वयोजरसे यद्दधानः परित्मना विषुरूपो जिगासि वाजोनुते शवसस्पात्पन्तमुरुन्दोघम् धरुणम् देवराजः पदन्नतायुर्गुहादधानो महोराजे चितयन्नत्रिमस्पः बृहद्वयो हि भानवेर्चा देवायाग्नये यम् मित्रम् न प्रशस्तिभिर्मर्ता सोदधिरे पुरः स हिद्युभिर्जनानाम् होता दक्षस्य बाह्वोः विहव्यमग्निरानुषद्भगो न वारमृण्वति अस्य स्तोमे मघो नः सख्ये वृद्धशोजिषः विश्वायस्मिन् तु विश्वणि समर्ये शुष्ममादधुः अधाह्यग्न एषाम् सुवीर्यस्य मंहना तमिद्यह्वन्न रोदसी परिश्रवो बभूवतुः नून एहि वार्यमग्ने गृणान आभर ये वयं च सूरयः स्वस्ति धामहे सचोतैधि पृत्सुनो वृधे आयज्ञैर्देवमर्त्य इत्थातव्याम् समूतये अग्निम् कृते स्वध्वरे पूरुरीळीतावसे अस्य हि स्वयशस्तर आसापि धर्मन्मन्यसे तन्नाकम् चित्रशोचिषम् मन्द्रम् परो मनीषया अस्य वासा उवर्चिषाय आयुक्ततुजा गिरा दिवो नयस्य रेतसा बृहच्छोचन्त्यर्चयाः अस्य क्रत्वा विचेतसो दस्मस्य वसुरथ अथा विश्वासुहव्योऽग्निर्विक्षुः प्रशस्यते नून इद्धिवार्यमासा सचन्तसूरयाः ऊर्जो न पादभिष्टये पाहि शग्धिः स्वस्तय उतैधि पृत्सुनो वृधे प्रातरग्निः पुरप्रियो विशस्तवेतातिथिः विश्वानियो अमर्त्यो हव्यामर्तेषु रण्यते विताय मृक्तवाहसे स्वस्य दक्षस्य मंहना इन्दुम् सधत्त आनुषक्स्तोतादित्ते अमर्त्य तम्बो दीर्घायुषोजिषम् गिराहुवे मघोनाम् अरिष्टो येषाम् रथो व्यश्वदावन्नीयते चित्रावायेषु दीधितिरासन्नुत्थापान्ति ये
स्तीर्णम् बर्हिः स्वर्णरे श्रवांसि दधिरे परि ये मे 50 ददुरश्वानाम् सधस्तुते युमदग्ने महिश्रवो बृहत्कृतिमघोनाम् द्रुपदमत नृणाम् अभ्यवस्थाः प्रजायन्ते प्रवौरेर्वौरिश्चिकेत उपस्थे मातुर्विचष्टे जुहुरे विचितयन्तो निमिषम् द्रम्णम् वान्ति आदृढाम् पुरम् विविशुः आश्वैत्रेयस्य जन्तवोऽद्युमद्वर्धन्त कृष्टजाः निष्कग्रीवो बृहदुक्थ एनामध्वानवाजयुः प्रियम् दुग्धम् न काम्यमरामिराम्योः सजाः घर्मो न वाजजठरो दब्धः शश्वतो दभाः क्रीडन्नो रश्माभुवः सम्भस्मना वायुना वेविदानः ता अस्य सन्दृशजो न तिग्माः सुसंसिता वक्ष्यो वक्षणे स्थाः यमग्ने वाजसातमत्पम् चिन्मन्यसे रयिम् तन्नो गीर्भिः श्रवाय्यम् देवत्रापनयायुजम् ये अग्ने नेरयन्ति ते वृद्धा उग्रस्य शवसः अपद्वेषो अपह्वरोऽन्यव्रतस्य सश्चिरे होतारन्तावृणीमहेऽग्ने दक्षस्य साधनम् यज्ञेषु पूर्व्यम् गिरा प्रयस्वन्तो हवामहे इत्था यथा आत ऊतये सहसा वन्दिवे दिवे राजऋताय सुक्रतो गोभिष्यामसधमादो वीरैः स्यामसधमादाः मनुष्वत्वानिधीमहि मनुष्वत्समिधीमहि अग्ने मनुष्पदम् गिरो देवान् देवयते यज त्वम् हि मानुषे जनेऽग्ने सुप्रीत इध्यसे सृजस्त्वायन्त्यानुषक्सुजात सर्पिरासुते त्वाम् विश्वे सजोषसो देवासो दूतमक्रत सपर्यन्तस्त्वाकवे यज्ञेषु देवमीळते देवम् वो देवयज्ञयाग्निमीळीतमर्त्याः समिद्धः शुक्रदीदिहृतस्य यो निमासदः सस्य यो निमासदः प्रविश्वसामन्न त्रिवदर्चाः पावकशोचिषे यो अध्वरेष्वीड्यो होता मन्द्रतमो विशि ज्ञा अग्निम् जातवेदसन्दधाता देवमृत्विजम् प्रजज्ञये त्वानुषगद्या देवम् यजस्तमः चिकित्पिन्मनसन्ता देवम् मर्ता स ऊतये वरेण्यस्य देवस इयानासो अमन्महि अग्ने जिगिध्या अस्य न इदम् वचः सहस्य तन्त्वा सुषिप्रदम्पते स्तोमैर्वर्धन्त्यत्र योगीर्भिः शुम्भन्त्यत्रयः अग्ने सहन्तमाभरद्युम्नस्य प्रासहारयिम् विश्वायश्चर्षणीरभ्या आसावाजेषु सासहत् तमग्ने प्रतनाशहम् रयिम् सहस्व आभर त्वम् हि सत्यो अद्भुतो दाता वाजस्य गोमतः विश्वे हि त्वा सजोषसो जनासो रक्तपर्षः होतारम् सद्मसु प्रियम् यन्ति वार्याः पुरो सहिष्मा विश्वचर्षणिरभिमाति सहो दधे अग्न एषु क्षयेष्वारेवन्नः शुक्रदीदिद्युमत्पावकदीदिः अग्ने त्वन्नो अन्तम उतत्राता शिवो भवावरोध्याः वसुरग्निर्वसुश्रवा अच्छा नक्षिद्युमत्तमम् रयिन्दाः स नो बोधिश्रुधिहवमुरुष्याणो अघायतः समस्मात् तन्त्वा चोतिष्ठदीदिवः सुम्नाय नूनमीमहे सखिभ्यः अच्छा वो अग्निमवसे देवङ्गासि स नो वसुः रासत्पुत्रऋषूणामृता वा पर्षति द्विषः स हि सत्योऽयम् पूर्वे चिद्देवासश्चिद्यमेधिरे होतारम् मन्द्रजिह्वमित्सुदीतिभिर्विभावसुम् स नो धीते वरिष्ठया श्रेष्ठया च सुमत्या अग्ने रायोदिदेहिनः सुवृत्तिभिर्वरेण्य अग्निर्देवेषु राजत्यग्निर्मर्त्येष्वाविशन् अग्निर्नोऽहम् यवाहनोऽग्निम् देभिः सपर्यत अग्निस्तु विश्रवस्तमन्तु विब्रह्माणमुत्तमम् अतोऽर्तम् श्रावयत्पतिम् पुत्रम् ददाति दाशुषे अग्निर्ददाति सत्पतिम् सा साहयो युधा नृभिः
अग्निरत्यम् रघुष्यतम् जेतारमपराजितम् यद्बाहिष्ठम् तदग्नजे बृहदर्च विभावसो महिषे वत्पद्रयिस्त्वद्वाजा उदीरते तपद्युमन्तो अर्चजोऽग्रावे वोच्यते बृहत् उतो ते तम् यतुर्यथा स्वानो अर्तत्मना दिवः एवाम् अग्निम् वसूयवः सहसानम् ववन्दिम स नो विश्वा अतिद्विषः पर्षन्नावेव सुक्रतुः अग्ने पावकरोचिषा मन्द्रया देवजिह्वया आदेवान् वक्षि च तन्वा घृतस्नवेमहे चित्रभानो स्पर्दृशम् देवाङ्गावीतये वः वीतिहोत्रन्त्वा कवेद्युमन्तम् समिधीमहे अग्ने बृहन्तमध्वरे अग्ने विश्वेभिरागहि देवेभिर्हव्यदातये होतारन्त्वा वृणीमहे यजमानाय सुन्वत आग्ने सुवीर्यम् वः देवैरासत्सि बर्हिषि समिधानः सहस्रजिदग्ने धर्माणि पुष्यसि देवानाम् दूत उक्थ्याः ज्ञा अग्निम् जातवेदसंहोत्रवाहञ्जविष्ठ्यम् तथा ता देवमृत्विजम् प्रयज्ञयेत्वानुषगद्या देवम् व्यतस्तमः स्तृणीत बर्हिरासदे एदम् मरुतो अश्विना मित्रस्येदम् तु वरुणः देवासः सर्वया विशा अनस्वन्ता सत्पतिर्मामहे मेघा वाचे तिष्ठो असुरो मघोनाः वृष्णो अग्ने दशभिः सहस्रैर्वैश्वानरत्र्यरुणश्चिकेत यो मे शता च विंशतिम् च गोनाम् हरे च युक्ता सुधुरा ददाति वैश्वानरसुष्टुतो वा वृधानोऽग्ने यच्छत्र्यरुणाय शर्मा एवाते अग्ने सुमतिम् च कानो न विष्ठाय नवमन्त्रसदस्युः यो मे गिरस्तु विजातस्य पूर्वीर्युक्तेनाभित्र्यरुणो गृणाति यो म इति प्रवोचत्यश्वमेधाय सूरजे दददृता सनीयते तदन्मेधामृतायते यस्य मा परुषाः शतमुद्धर्षयन् चुक्षणाः अश्वमेधस्य दानाः सोमा इव त्र्याशिरः इन्द्राग्ने शतदाउन्यश्वमेधे सुवीर्यम् क्षत्रम् धारयतम् बृहद्दिवि सूर्यविभाजनम् समिद्धो अग्निर्दिविशोतिरश्रेत् प्रत्यङ्गुषसमुर्विजा विभाति एति प्राची विश्ववारा नमोभिर्देवाङ्गीळाना हविषा घृताची समिध्यमानो अमृतस्य राजसि हविष्कृण्वन्तम् सजसे स्वस्तये विश्वम् सधत्ते द्रविणयमिन्वस्यातिथ्यमग्ने विचधत्त इत्पुरः अग्ने शर्धमहते सौभगाय तपद्युम्नान्युत्तमानि सन्तो सञ्जास्पत्यम् सुयममा कृणुष्व शत्रो यतामभितिष्ठामहांसि समिद्धस्य प्रमहसोऽग्ने वन्दे तव श्रियम् वृषभोद्युम्नवाङ्गसि समध्वरेष्विध्यसे समिद्धो अग्न आहुत देवान्यक्षिस्वध्वर त्वम्भिहौयवाळसि आजुहोतादुवस्यताग्निम् प्रयत्यध्वरे वृणेध्वम् हौयवाहनम् त्र्यर्यमामनुषो देवता दात्रीरोचना दिव्याधारयन्त अर्चन्ति त्वा मरुतः पूतदक्षास्त्वमेषामृषिरिन्द्रासि धीराः अनुयतीम् मरुतो मन्दसानमार्चन्निन्द्रम् पपिवांसम् सुतस्य आदत्त वज्रमभियदहिंहन्नपो यह्मीरसृजत्सर्तवाउ उत ब्रह्माणो मरुतो मे अस्येन्द्रः सोमस्य सुषुतस्य पेयाः तद्धि हव्यम् मनुषेगा अविन्ददहन्नहिम् पपिवाम् इन्द्रो अस्य आद्रोदसे पितरम् विष्कभायत्संव्यम्यानश्चिद्भियसे मृगङ्काः जिगर्तिमिन्द्रो अपदिर्गुराणः प्रतिश्वसन्तमवदानवम् हन् अथ क्रत्वा मघवन्तुभ्यम् देवानुविश्वे अददुः सोमपेयम् यत्सौर्यस्य हरितः पतन्देः पुरः सतेरुपरा एतशेकः न वयदस्य नवतिम् च भोगान् साकम् वज्रेण मघवा विपृश्चत् अर्चन्तेन्द्रम् मरुतः सधस्थेत्रैष्टुभेन वचसा बाधतद्याम् सखा सख्ये अपचत्तोऽयमग्निरस्य क्रत्वा महिषात्रे शतानि
त्रिसाकमिन्द्रो मनुषः सरांसि सुतम् पिबद्वृत्रहत्याय सोमम् त्रियच्छता महिषाणामघोमा स्त्रीसरांसि मघवाः सोम्यापाः कारन्न विश्वे अह्वन्त देवाभरमिन्द्राय यदहिम् जघान उशनायत्सहस्यैरयादम् गृहमिन्द्रजोजुबानेभिरश्वैः वन्वानो अत्र सरथै ययाथ कुत्सेन देवैरवनोर्हशुष्णम् प्राण्यच्चक्रमबृहः सूर्यस्य कुत्सायान्यद्वरिवो यातवेकः अनासोदस्योऽङ्ग्रमृणोऽवधेन लिदुर्योण आवृणम् वृद्ध्रवाचः स्तोमासस्वा गौरिवीतेरवर्धन्नरन्धयो वैदथिनाय विप्रुम् आत्वा मृदिष्वा सख्याय चक्रे पचन् भक्तेरपि वः सोममस्य नवग्वासः सुतसो मास इन्द्रम् दशग्वासो अभ्यर्चन्त्यर्कैः गव्यन्ति दूर्वमपिधानवन्तम् तम् चिन्नरः शशमाना अपौरन् कथो नु ते परिचराणि विद्वान् वीर्यामघवन्या चकर्था याचो नु नव्याः कृणवश्रविष्ठप्रेदुता ते विदथे शुभ्रवाम एता विश्वा च कृवामिन्द्रभूर्यपरीतो जनुषा वीर्येण याचिन्नु वज्रिन् कृणवोदधृष्मान्नते वर्तात विश्या अस्ति तस्याः इन्द्रब्रह्म क्रियमाणाजुषस्वजाते सविष्ठनव्या अकर्म वस्त्रेव भद्रा सुकृता वसूयोरथम् नधीरस्वपा अतक्षम् क्वा अस्य वीरः को अपश्यदिन्द्रम् सुखरथमीयमानम् हरिभ्याम् यो राजा वज्री सुतसोममिच्छन्ततो को गन्ता पुरुहूत ऊती अवाजचक्षम् पदमस्य सस्वरुग्रन्निधातुरन्वाजमिच्छन् अपृच्छमन्याम् उदतेम आहुरिन्द्रम् नरो बुबुधाना अशेम प्रणुवयम् सुते याते कृतानीन्द्रप्रवामयानि नो जुजोषः वेदत विद्वान् शृणवच्च विद्वान् महतेजम् मघवा सर्वसेनः स्थिरम् मनश्च कृषे जात इन्द्रवेशीदेको युधये भूयसश्चित् अस्मानम् चिच्छवसादिद्युतो विविदो गवामूर्वमुश्रियाणाम् परो यत्त्वम् परम आजनिष्ठाः परावतिश्रुत्यन्नाम बिभ्रत् अतश्चिदिन्द्रादभयन्त देवा विश्वा अपो अजयद्दासपत्नीः तुभ्येदेते मरुतः सुषेवा अर्चन्त्यर्कम् सुन्वन्त्यन्धाः अहिमोहानमप आशयानम् प्रमायाभिर्मायिनम् सक्षदिन्द्राः विशो मृधो जनुषादानमिन्वन्नहन् गवामघवन्सञ्चकानः अत्रादासस्य नमुचे शिरो यदवर्तयो मनवे गातुमिच्छन् युजम् हिमामकृथा आदिदिन्द्रशिरो दासस्य नमुचेर्मथायन् अस्मानम् यत्स्वर्या अम्बर्वमानम् प्रचक्रिये वरोदसे मरुद्भ्याः स्त्रियो हि दास आयुधानि चक्रे किम् माकरन्न बला अस्य सेनाः अन्तर्ह्यक्षदुभे अस्य थेने अथोपप्रैद्युधयेदस्युमिन्द्राः समत्र गावोभितो लवन्तेः वत्सैर्वियुता यदासन् सन्ता इन्द्रो असृजतस्य शाकैर्यदीम् सोमासः सुषुता अमन्दन् यदीम् सोमा बभ्रुधोता अमन्दन्नरो रयेद्वृषभः सादनेषु पुरन्दरः पपिवाङ् इन्द्रो अस्य पुनर्गवामददादुश्रियाणाम् भद्रमिदम् वृषमा अग्ने अक्रङ्गवाम् चत्वारि ददतः सहस्रा ऋणम् च यस्य प्रयतामघानि प्रत्यग्रभीष्मधृतमस्य नृणाम् सुपेशसम्मावसृजन्त्यस्तङ्गवाम् सहस्रैरुषमासो अग्ने तीव्रा इन्द्रममन्दुः सुतासोक्तोर्व्युष्टौ परितज्ञायाः औच्छत्सारात्रे परितज्ञायाम् ऋणम् च ये राजनिरुषमानाम् अत्यो न वाजी रघुरज्यमानो बिभ्रुश्चत्वार्यसनत्सहस्रा चतुःसहस्रङ्गम् यस्य पश्वः प्रत्यग्रभीष्मरुषमेष्मग्ने घर्मश्चित्तप्तः प्रवृजेय आसेद यस्मयस्तम् वादामभिप्राः इन्द्रो रथाय प्रवतम् कृणोति यमध्यस्थान् मघवाजयन्तम् योथेव पश्वोऽव्युनोति गोपा अरिष्टो याति प्रथमः सिषासन्
आप्रद्रवहरिवो मा विवेनः पिशङ्कराते अभिनः सचस्व महित्वदिन्द्रवस्यो अन्यदस्य मेनांश्चिज्जनिपतश्च कर्थ विद्यत्सहः सहस आजनिष्टदेदिष्ट इन्द्र इन्द्रियाणि विश्वाः प्राचोदयत्सुदुघा वौरे अन्तर्विज्योतिषा सम्भवृत्वत्तमो वः अनवस्ते रथमश्वाय रक्षन् दृष्टा वज्रम् पुरुहोदद्युमन्तम् ब्रह्माण इन्द्रम् महयन्तो अर्कैरवर्धयन्नः जेहन्त वाओ वृष्णे यत्ते वृषणो अर्कमर्चानिन्द्रग्रावाणो अदितिः सदोषाः अनश्वासो ये पवयो रथा इन्द्रेदिता अभ्यवर्तन्त दस्योन् प्रते पूर्वाणि करणानि वोचम् प्रनूतनामखवन्या चकर्था शक्ते एवो यद्विभरा रोदसे उभे जयन्नपोमनवेदानुचित्राः तदिन्नुते करणन्दस्म विप्राहि यद्घ्नन्नोजो अत्रामिमीथाः शुष्णस्य चित्परिमाया अगृह्णाः प्रभित्मय्यन्नपदस्योऽङ्ग्रसेधः त्वमपो यदवेतुर्वशायारमयः सुदुघाः पार इन्द्र उग्रमया तमवहोहपुत्सं संहयद्वामुशनारन्तदेवाः इन्द्रापुत्सावहमानारथेना वामत्या अपि कर्णे वहन्तो निश्ये मध्योऽथमथो निःश्रधस्तान्मघो नो हृदो वरथस्तमांसि वातस्य युक्तान् सुयुजश्चिदश्वान् कविश्चिदेशो अजगन्नवस्युः विश्वे ते अत्र मरुतः सखाय इन्द्रब्रह्माणि तविषेमवर्धन् सूरश्चिद्रथम् परितक्म्यायाम् पूर्वम् करतु परञ्जो युवांसम् भरच्चक्रमेतशः संवृणाति पुरोदधत्स निष्यसि क्रतुन्नः आयञ्जना अभिचक्षे जगामेन्द्रः सखायम् सुतसोममिच्छन् वदन् ग्रावा भवेदिम् भ्रियाते यस्य जीरमध्वर्यवश्चरन्ति ये चाकनन्तनूते मर्ता अमृतमोते अम्भारन् वाबन्धियज्योऽङ्घृततेषु देह्यो योजनेषु येषु ते स्याम अदर्दनुत्समसृजो विखानि त्वमर्णवान् वद्वधानाम् अरम्णाः महान्तमिन्द्रपर्वतम् वियद्वसृजो विधारा अवदानवम् हन् त्वमुत्साङ्गृतुभिर्पर्वतधानाम् अलम्भ ओधः पर्वतस्य वज्रिन् अहिन्द्रियुग्रप्रयुतम् शयानञ्जखन्वाम् इन्द्रतविषेमदत्ताः यस्य चिन्महतो निर्मृगस्य वधर्जघानतविषेभिरिन्द्राः य एक इदमप्रतिर्मन्यमान आदस्मादन्यो अजनिष्टतव्यान् यञ्चिदेषाम् सुरजा वदन्तम् विहोनपातम् सुवृधन्तमोगाम् वृषप्रभर्मादानवस्य भावम् वज्रेण वज्रेणशुष्णम् क्यञ्चिदस्य क्रतुभिर्निषत्तममर्मणो विददिदस्य मर्म यदेम् सुक्षत्रप्रभृतामदस्य निरुत्सन्तम् तमसि हर्म्येधाः त्यञ्चिदित्थाकत्पयम् शयानमसूर्ये तमसि वा वृधानम् तञ्चिन्मन्दानो वृषभः सुतस्योच्चैरिन्द्रो अपकूर्या जघान उद्यदिन्द्रो महते दानवायवधर्यविष्टसहो अप्रतीतम् यदेम् वज्रस्य प्रभृतौ ददाम विश्वस्य जन्तोरथमञ्चकार त्यञ्चिदर्णम् मधुपम् शयानमसिन्वम् पौरम् मह्याददुग्रह अपारमत्रम् महतावधेन निदुर्योण आवृणम् वृद्ध्रवाचम् को अस्य शुष्मन्तविषेम्बरात एकोधना भरते अप्रतीतः इमे चिदस्य ज्रयसोनुदेवी इन्द्रस्यौजसोऽभियसा जिहाते न्यस्मै देवी स्वतिर्जिहीत इन्द्राय गातुरुषते वजेमे संयदोजो युवते विष्णमाभिरनुस्वधाम्ने क्षितयो नमन्त एकन्नुत्वा सत्पतिम् पाञ्चजन्यम् जातम् शृणोमि यशसञ्जनेषु तन्मे जगृभ्र आशसो नविष्ठम् दोषावस्तोर्हवमानास इन्द्रम् एवाहित्वा मृतुथा यातयन्तम् मघाविप्रेभ्यो ददतम् शृणोमि किन्ते ब्रह्माणो गृहते सखायो ये त्वायानि दधुः काममिन्द्रा। इति चतुर्थाष्टके प्रथमोऽध्यायः।